हरि ओम। सर्वेभ्यः स्वागतं व्याहरामि। अद्य चर्चावेदिकायाम् अस्माकं गुरुजी काप्रे महोदयम् आह्वयामि। नमस्कारः महोदय। सर्वेभ्यः अतिथिदेवेभ्यः सर्वेभ्यः स्वागतं व्याहरामि। नमस्कारः। अद्य मार्गशीर्ष बहुल एकादशी रविवासरे सदाचारस्वरूपस्य नवदशभागः प्रारम्भं कुर्मः। प्रथमं वन्दे मातरं गीतं गायामः। बाबू महोदय, वन्दे मातरं गीतं गायतु। अस्तु। वन्दे मातरम् वन्दे मातरम् सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरम् वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्कुसुमिता द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम् वन्दे मातरम् वन्दे मातरम्। धन्यवादः। हरि ओम। प्रार्थना। प्रथमं एकं निमिषं ध्यानम्। ओम ओम ओम। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतभिः सीदसादनम्। ॐ महागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवत्र्यवतु। ॐ महासरस्वत्यै नमः। हरिः ॐ। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमय। ॐ शान्ति शान्ति शान्ति। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। हरिः ओम। सर्वेभ्यः स्वागतं व्याहरामि। अद्य प्रवचनकर्ता अस्माकं गुरुजी काप्रे महोदयम् आह्वयामि। आरम्भं करोतु महोदय। धन्यवादः। नमस्कारः। हरि ओम। हरि ओम। नमः सर्वेभ्यः। आरम्भं कुर्मः वा? आरम्भं करोतु महोदय। अस्तु।
धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपो जयति। नमः सर्वेभ्यः। वेद संस्कृति समिति द्वारा प्रवर्तिते अस्मिन् सनातन स्वरूप चिंतन मालिकायाम् अद्य 19तमं वाक्कुसुमं समर्पयितुम् उद्युक्तोऽस्मि। तद्वयं क्रमशः अग्रे गच्छामः। इदानीं किञ्चित् कालम् अहं विषयान्तरं किञ्च अस्माकं संकल्प भाग एकम् अंशं दर्शयितुं वक्तुम् इच्छामि। तत् कृपया अनुमोदताम्। अस्तु महोदय। इदानीम् अहं भाग्यनगरस्य हस्तिनापुरप्रान्ते सन्तोषी मातुः देवालयः अस्ति। अस्मिन् देवालये इदानीं जायमानमस्ति ऋग्वेदस्य सम्पूर्णं घनपारायणम्। पारायणकर्ता वेदमूर्तिः अभिनवः। पारायणम् इदं 28 दिनाङ्के आरब्धं फेब्रुवरी मासस्य 11 दिनपर्यन्तं भविष्यति। इदानीं पारायण मध्ये एव वयं स्मः। एषः पारायणकर्ता अभिनवः इदानीं भवतां सर्वेषां पुरतः उपविष्टः। तस्य पृष्ठभागे वयं चित्रे पश्यामः आचार्यं ब्रह्मश्री ऋग्वेदभास्करं सूर्यनारायण घनपाठिनं। भाग्यनगरे एव वेदभवनम् इति संस्थायां गुरोः सकाशात् सम्पूर्णं ऋग्वेदम् अधीत्य इदानीम् एषः युवकः घनपारायणे कृतसङ्कल्पः। इतः पूर्वमेव द्वितीयाष्टकं समाप्तम्। इदानीं तृतीयाष्टकं तृतीयं मण्डलं च प्रवर्तते। अत्र ऋग्वेदस्य तृतीयमण्डले मंत्रद्रष्टा ऋषिः अस्ति गाथी विश्वामित्रः। चतुर्थमण्डलस्य द्रष्टा अस्ति गौतमः वामदेवः। एतयोः द्वयोः अपि द्वे मण्डले तृतीयाष्टकसंहितायां पठितानि भवन्ति। इतोपि किञ्चित् कालं घनपारायणस्य समयः अस्ति। किञ्च मध्ये सर्वे अस्माकं समयः उपस्थितः इति अहं पारायणं मध्ये स्थगयित्वा तस्य विषये विवरणं कुर्वन् अस्मि। एषः मण्डपः अस्ति। अत्र अनेके वेदछात्राः वेदपण्डिताः आगच्छन्ति, शृण्वन्ति, प्रमुदिताः भवन्ति। अद्यैव प्रातः उत्तरादिमठस्य श्रीचरणानां तत्र पूज्यपादानां सत्यप्रमोदतीर्थानाम् आगमनमासीत्। तेषाम् अनुग्रहभाषणमपि अत्र अद्य प्रातः आसीत्। इतः पूर्वं पुष्पगिरिशङ्कराचार्याः तथैव पूनी आन्ध्रदेशस्य सच्चिदानन्द आश्रमस्य सच्चिदानन्दस्वामिनः आगताः। श्वः परश्वः हम्पी मठस्य शङ्कराचार्याः आगमिष्यन्ति। काञ्ची आचार्याः अपि आगन्तुम् उत्तरायण
काले आगच्छन्ति इति तैः सूचितमस्ति, अनुगृहीतमस्ति। तदिदं ऋग्वेदघनपारायणम्। ये वेदं जानन्ति पठन्ति तेषां तु उत्तमः परिचयः भवत्येव, किञ्च अस्माकं सर्वेषां सदस्यानां कृते चतुर्षु वेदेषु ऋग्वेदः भवति प्रथमः। यद्यपि पूर्वं ऋग्वेदस्य 21 शाखाः आसन्, किञ्च इदानीं मुख्यतया एका एव शाखा सर्वत्र पठ्यते, सा नाम शाकलशाखा। कुत्रचित् बाष्कलशाखा पाठकाः सन्ति इति शृणुमः, किञ्च साक्षात् विशेषः परिचयः नास्ति। ऋग्वेदस्य शाकलशाखायां संहिताग्रन्थः भवति 64 अध्यायात्मकः, यत्र 81 संख्याकाः अनुवाकाः, 10 संख्याकानि मण्डलानि, 8 अष्टकानि, सहस्राधिकं सूक्तानि, 10,000 ऋचः, एवं संहितास्वरूपं। प्रायः सर्वेपि संहितामन्त्राः आधान प्रभृति सत्रान्त श्रौत यज्ञेषु तथा च गर्भाधान प्रभृति अंतिम संस्कार पर्यन्तं स्मार्त कर्मसु च एते मंत्राः पठिताः भवन्ति। अनेन सह ऐतरेय ब्राह्मणम्, ऐतरेयम् आरण्यकम्, उपनिषत् च एतत् सर्वं मिलित्वा शाखा इति पठ्यते। तत्र पुनः वेदेन सह 6 अंगानि भवन्ति, प्रायः सर्वे जानन्ति। छन्दः पादौ तु वेदस्य, हस्तौ कल्पोऽथ पठ्यते। ज्योतिषाम् अयनं चक्षुः, निरुक्तं श्रोत्रमुच्यते। शिक्षाघ्राणं तु वेदस्य, मुखं व्याकरणं स्मृतं। तस्मात् साङ्गमधीत्येव ब्रह्मलोके महीयते। थोडं इकडे केलं लक्ष द्यायचं। आता मी बोलते म्हटल्यावर माझ्याकडे घायला पाहिजे ना, माईक इकडे आणून स्टैंड पर। एवं षडंगयुक्तस्य वेदस्य यः अध्ययनं करोति सः दशग्रन्थी इति लोके प्रसिद्धमस्ति। एवमेव वेदस्य विशिष्टाध्ययनं केवलं संहिताभ्यासेन पूर्णं न भवति। यथा उपनिषत्सु प्रतिपादितमस्ति, संहितापाठस्य निर्भुजपाठः इति, पदपाठस्य प्रतृण्णपाठः इति, क्रमपाठस्य उभयतो मन्तरेण पाठः इति त्रिविधाः पाठाः। नाम मन्त्राणां पठनं त्रिविधं भवति। उदाहरणं ऋग्वेदस्य प्रथमं मन्त्रं सर्वे जानन्ति, ओम अग्निमि एळे पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमम्। एषः संहितापाठः। संहितापाठः इत्युक्तौ वयं व्याकरणशास्त्रे पश्यामः, परस्सन्निकर्षः संहिता, पदानाम् अतिशयतः सन्निधिः संहिता संज्ञा स्यात्। इतः आरभ्य संहिता तत्त्वविषये नैकानि वैशिष्ट्यानि, नैके विशेषाः संहितोपनिषत्सु प्रतिपादिताः सन्ति। अन्ततो गत्वा
सामैवाहं संहितां मन्ये इति सिद्धान्तितं तत्र। अस्तु, यदा वयं मन्त्रपठनं वेदपाठः मूलपाठः इति वदामः तत्र संहितापाठः एव अपेक्षते। जपादिषु होमादिषु पारायणादिषु अनुष्ठाने च केवलं मन्त्राणाम् एव विनियोगः नाम संहिता पाठस्य एव तत्र प्रयोगः भवति। ऋषयः तस्यैव संहिता पाठस्य दार्ढ्यार्थं ततश्च अर्थज्ञानोपयोगार्थं पाठनयोग्यतार्थं तस्य पदानि पठन्ति। वेदमन्त्रेषु पदपाठनिर्धारणं बहु कष्टतरं कार्यं भवति। वयं सामान्यतया रामायणे एव पठामः, विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः इति प्रथमे सर्गे एव वाक्यम् आगच्छति। तत्रैव बहवः अत्यन्तं कष्टम् अनुभवन्ति। अत्र पदं का विभक्तिः कथं पदच्छेदः इति ज्ञातुं कष्टम् अनुभवन्ति। यदि वयं दक्षिणामूर्ति स्तोत्रादिकं पठामः तर्हि ततोपि काठिन्यम् अनुभवामः। यतोहि व्याकरणमन्तरा पदज्ञानं न सिद्ध्यति। अतएव पदवाक्यप्रमाणपारावारपारिणाः इति यत्र वदामः तत्र पदज्ञाः इत्युक्तौ व्याकरणज्ञाः इत्यर्थः। यतोहि सुप्तिङन्तं पदम् इति व्याकरणे पाणिनिः अस्मान् बोधयति। वेदे तावत् पदपाठस्य बहु काठिन्यं भवति। अन्यच्च यदि पदपाठः स्पष्टः निर्दुष्टः शुद्धः न स्यात् तर्हि अर्थज्ञानं क्लेशाय अनर्थोपि भवितुमर्हति। पुनश्च अध्यापने अनुष्ठाने अपि कष्टम् अनुभवामः। यतोहि अग्निष्टोमादि यज्ञेषु यदा शस्त्ररूपं ऋङ्मन्त्रं पठामः तत्र पदशः अर्धर्चशः ऋक्षः एवं त्रिविधतया मन्त्रस्य पठनं क्रियते। अतः पदज्ञानं बहु आवश्यकम् अस्ति। अतः वेदस्य पदपाठः विशिष्टो भवति। यद्यपि रामायणस्य महाभारतस्य सर्वस्यापि वाङ्मयस्य पदपाठः आवश्यकः एव, किञ्च तत्र पदानाम् अवगमनम् अतिकठिनं नास्ति। वेदे पदबोधः कठिनः, ततोपि काठिन्यं भवति स्वरप्रक्रियायां। यतोहि स्वरसहितः खलु वेदः पठ्यते। यदि स्वरस्य किं वदामः अपराधः भवेत् अथवा स्वरे दोषः भवेत् तर्हि महर्षिः पाणिनिः एव शिक्षायां वदति विस्वरं व्याधिपीडितम्। यदि स्वरदोषयुक्तं कश्चन पठति तर्हि सः वेदपठनेन आरोग्यापेक्षया अनारोग्यमेव प्राप्नोति। व्याधिपीडितं तस्य शरीरं भवति। अतः स्वरज्ञानं बहु आवश्यकं भवति। इदानीं पदपाठः कथं भवति इति निवेदयामि। यथा अस्माभिः पठितम् अग्निमीळे संहितायां तत्र कथं स्वराः सन्ति इति एकवारम् आलोचयन्तु। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजम् एवं स्वराः सन्ति खलु। अस्यैव पदपाठे कथं स्वराः अपि भिद्यन्ते इति पश्यन्तु। अग्निम् ईळे पुरोहितं यज्ञस्य देवं ऋत्विजम् एवं पदपाठः भवति। ततः परं
यतो हि पदपाठे संहिता स्वरस्य आघातो भवति इति स्मारणार्थं स्वराघात दोष निवारणार्थं अवधानार्थं वेद रक्षणार्थं च तृतीयः पाठः प्रसिद्धः अस्ति। सः नाम लोके क्रमपाठः इति लोके तस्य प्रसिद्धिः, वेदे तस्य निर्भुजपाठः इति वदन्ति। उदाहरणं वदामि अस्यैव वाक्यस्य। अग्निम् ईळे पुरहाहितं यज्ञस्य देवं ऋत्विजम् एवं पदानि सन्ति खलु। अत्र द्वयोः पदयोः संहितापठनेन क्रमः सिद्ध्यति। प्रथमपदस्य त्यागः नाम पूर्वपदस्य त्यागः, उत्तरपदस्य पठनम् एवं प्रकारेण। यथा अग्निमीळे ईळे पुरोहितं पुरोहितं यज्ञस्य पुरोहितमिति पुरहाहितं यज्ञस्य देवं देवं ऋत्विजं ऋत्विजमित्यृत्विजम् एवं भवति क्रमपाठः। यः संहितापाठं पठति संहितापाठकः इहलोकसुखानि अनुभवति। यः पदपाठं सम्यक् जानाति सः स्वर्गलोकसुखान्यनुभवति। यः क्रमपाठं जानाति सः उभयलोकमपि प्रीणाति, उभयलोकफलमपि अनुभवति इति क्रमपाठिनः पुण्यविशेषः अपि शास्त्रेषु प्रतिपादितः। अस्तु, एवं संहितापाठः, पदपाठः, क्रमपाठः एतेषां त्रयाणां पाठानां मिलित्वा प्रकृतिपाठाः इत्येव संज्ञा। संहितापाठः यथा प्रकृतिपाठः, पदपाठः अपि प्रकृतिपाठः, क्रमपाठः अपि प्रकृतिपाठः एव। इतः परं ऋषयः विकृतिपाठाः बोधयन्ति। ते च अष्टसङ्ख्याकाः सन्ति। जटा, माला, शिखा, रेखा, ध्वजः, दण्डः, रथः, घनः अष्टौ विकृतयः प्रोक्ताः क्रमपूर्वा महर्षिभिः। एवं अष्टौ विकृतिपाठाः प्रसिद्धाः सन्ति। सर्वेषां विवरणम् इदानीं न वदामि, समयः नास्ति अधिकः, अस्माकं मुख्यः विषयः अपि सः नास्ति। वेदस्य वेदत्वे ये अनेके अंशाः मीमांसा शास्त्रेषु प्रतिपादिताः सन्ति, तेषु अन्यतमः मुख्यः अंशः भवति अक्षराणां स्वराणाम् आनुपूर्विक्रमः। वेदाक्षराणां यः आनुपूर्विक्रमः अस्ति सोऽपि अपौरुषेयः इति सिद्धान्तितम्। वेदः स्वयम् अपौरुषेयः, स्वतः प्रमाणं, परमं प्रमाणम् इति वदन्ति। तत्र जटादिपाठेषु आनुपूर्विक्रमं विहाय परिवर्त्य पठ्यते इति कारणेन जटादिपाठानां विकृतिपाठः इति संज्ञा। नाना अनुपूर्वेः विकृतिः भवति। उदाहरणं वदामि। अग्निम् ईळे, अत्र पदद्वयं, चत्वारि अक्षराणि। अग्निम् ईळे एवमेव अनयोः पदयोः आनुपूर्विक्रमः। अग्निं पदं प्रथमं वक्तव्यम्, ईळे पदम् अनन्तरं वक्तव्यम्। तृतीयं पदं पुरोहितं, चतुर्थं पदं यज्ञस्य, पञ्चमं देवं, षष्ठं ऋत्विजम्। एवं क्रमशः यदा पदानि स्वरयुक्तः मन्त्रः पठ्यते तदा एव सः अपौरुषेयः वेदः भवति, शुद्धं वाक्यं भवति। अत्र जटादिपाठेषु किं भवति तर्हि उदाहरणेन एव वयं पश्यामः। यथा अग्निमी ईळ ईळे अग्निमग्निमी ईळे ईळे पुरोहितं पुरोहितमीळ ईळे पुरोहितं
पुरोहितं यज्ञस्य यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य पुरोहितमिति पुरहाहितं यज्ञस्य देवं देवं यज्ञस्य यज्ञस्य देवं देवमृत्विजं मृत्विजं देवं देवमृत्विजं ऋत्विजमित्यर्त्विजं एवं प्रकारेण अत्र किं जातं पश्यन्तु अग्निमेळे इति क्रमः अस्ति किञ्च ईळेऽग्निम् ईळे पदम् उक्त्वा अनन्तरम् अग्निपदस्य पठनम् एषः व्युत्क्रमः एषः आनुपूर्वेः विघातः एवं प्रकारेण आनुपूर्वेः विघातः जायते अस्मिन् पाठे इति कृत्वा अस्य पाठस्य विकृतिपाठः इति संज्ञा भवति एवं अष्टविधाः पाठाः विकृतिसंज्ञकाः नाम अष्टपाठेषु अपि आनुपूर्व्याः विकारो भवति सर्वेषां पाठानां स्वरूपविषये वयं पृथक् कदाचित् चिन्तनं कुर्मः यतो हि अद्य इदानीं घनपारायणमण्डपे घनपारायणमध्ये वयम् उपविष्टाः इति कारणेन घनपाठविषये एव किञ्चित् वदामि अनन्तरं वयं सर्वे मिलित्वा घनपाठं शृणुमः ततश्च समापयामः अद्यतनं समावेशम् तदर्थं क्षम्यताम् वस्तुतः अद्यतनः अस्माकम् अंशः अस्ति क्रमागतः अंशः अन्नदानमहिमा नित्यं यत् भोजनात् प्राक् पंचमहायज्ञानुष्ठानानन्तरम् अन्नदानम् अवश्यं विहितं शास्त्रे सदाचारत्वेन तस्य स्वरूपज्ञानं स्वरूपावबोधः स्वरूपचिन्तनम् अद्यतनविषयः तं विषयं स्मृत्वा वयं प्रकृतम् अनुसरामः तं विषयं वयम् अग्रे पुनः स्पष्टतया पश्यामः इदानीं प्रक्रान्तं नाम घनविषये पश्यामः घनपाठः वेदपाठेषु अन्तिमः वेदस्य ये 11 पाठाः सन्ति तेषु अन्तिमः पाठः घनपाठः घनपाठस्य लघु भेदाः सन्ति 4 घनः इति एकः घनवल्लभः इति एकः घनः भवति द्विविधः घनवल्लभः भवति द्विविधः तत्र पंचसन्धिना सह पठिते सति पंचसन्धिभिः सह पठिते सति द्वितीयः पाठः भवति पंचसन्धि विरहितः पाठः प्रथमः पाठः भवति लोके प्रसिद्धः यः घनपाठः सः एतेषु 4 पाठेषु तृतीयः पाठः भवति नाम प्रथमः घनवल्लभः प्रकृतिपाठस्य विकृतिपाठस्य च मध्ये सुखावबोधार्थं पंचसन्धिपाठः इति ऋषिभिः बोधितः अस्ति पंचसन्धिभिः सह पठितः घनः घनवल्लभः इति अन्तिमः पाठः भवति क्वचित् तादृशं पाठमपि केचन कुर्वन्ति किञ्च तदर्थं समयः अपि बहु अधिकः अपेक्षितो भवति क्लेशः अपि बहु अधिकः भवति इदानीं घनपाठस्य नाम घनवल्लभस्य स्वरूपम् आदौ वदामि प्रसिद्धस्य घनपाठस्य अत्र पदानां यदि वयं संख्यां स्वीकुर्मः यथा अग्निमेळे पुरोहितं यज्ञस्य देवं ऋत्विजम् अस्मिन् वाक्ये 6 पदानि सन्ति तत्र अग्निम् इत्युक्तौ 1 इळे इत्युक्तौ 2 पुरोहितम् इत्युक्तौ 3 यज्ञस्य 4 देवं 5
ऋत्विजं षष्ठं पदम् एवं पदसंख्यानुसारं यदि ज्ञास्यामः तर्हि एकं द्वे द्वे एकं एकं द्वे त्रीणि त्रीणि द्वे एकं एकं द्वे त्रीणि एवं यदा पठ्यते तदा घनपाठः इति वदन्ति। नाम अत्र प्रथमं पदं त्रिवारं पठ्यते, द्वितीयं पदं पञ्चवारं भवति, तृतीयं पदं च पञ्चवारं भवति। अग्रे प्रथमं पदं त्यक्त्वा द्वितीयं पदं त्रिवारं, तृतीयपदं पञ्चवारं, चतुर्थं पदं पञ्चवारम् एवं प्रकारेण अग्रे अग्रे गच्छति। पुनः द्वितीयपदस्य त्यागः, पञ्चमपदस्य पठनम्। एवं घनस्य सूत्रं वा स्वरूपं वा इति चिन्तयन्तु। इदानीं साक्षात् घनं शृण्वन्तु। अहम् अस्यैव मन्त्रस्य घनपाठं श्रावयामि। यथा अग्निमीळ ईळे अग्निमग्निमीळे पुरोहितं पुरोहितमीळे अग्निमग्निमीळे पुरोहितम्। अत्र किं जातम्? अग्निं पदं त्रिवारम् आगतम्, ईळे पदं पञ्चवारम् आगतम्, पुरोहितं पदं पञ्चवारं पठितम्। इदानीम् अग्रे कथं भवति घनपाठः? तर्हि अग्निं पदं विहाय ईळे ईळे पुरोहितं पुरोहितमीळ ईळे पुरोहितं यज्ञस्य यज्ञस्य पुरोहितमीळ ईळे पुरोहितं यज्ञस्य इति सावकाशं गणयामः तर्हि प्रत्येकस्य घनस्य यानि त्रीणि पदानि तेषु प्रथमं पदं त्रिवारं, द्वितीयं पदं पञ्चवारं, तृतीयं पदं पञ्चवारम् एवं 13 पदानां पठनेन एकः घनः भवति। एवं वाक्ये प्रथमं पदं त्रिवारं पठ्यते, द्वितीयं पदम् 8 वारं भवति, तृतीयप्रभृति सर्वाणि पदानि 13 वारं पठ्यन्ते। एवम् अस्ति घनपाठः। पुरोहितं यज्ञस्य यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवं देवं यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवं पुरोहितमिति पुरोहितं यज्ञस्य देवं देवं यज्ञस्य यज्ञस्य देवमृत्विजा मृत्विजं देवं यज्ञस्य यज्ञस्य देवमृत्विजं देवमृत्विजा मृत्विजं देवं देवमृत्विजं ऋत्विजमित्यृत्विजम्। एवं एकस्य वाक्यस्य घनपाठः एतावान् दीर्घः भवति। अत्र स्वरसन्धिः अक्षरसन्धिः द्वयोः अपि शुद्धता स्पष्टता आवश्यकी, पदानाम् अनुसन्धानम् आवश्यकम्। नैकानि वैशिष्ट्यानि सन्ति। यथा यत्र प्रगृह्यं पदं भवति, यत्र च सामासिकं पदं भवति, यत्र च उपसर्गयुक्तं पदं भवति, तत्र दुखण्डम् इति वदामः। यथा पुरोहितम् इति सामासिकं पदम्, अतः कारणेन पुरोहितमिति पुरोहितम् एवं तस्य स्पष्टता कर्तव्या भवति। तथैव वाक्यान्तस्य पदस्यापि ऋत्विजमित्यृत्विजम् एवं प्रकारेण वेष्टनम् इति वदन्ति। वेष्टनेन तस्य पठनं कर्तव्यं भवति। एवं प्रकारेण भवति घनपाठः। एवं सम्पूर्णसंहितायाः सम्पूर्णस्य वेदस्य घनपारायणम् इत्युक्तौ देवानाम् अत्यन्तं प्रीतिदायकं भवत्येव, श्रोतॄणाम् अपि बहु मनोहरम् आनन्ददायकं प्रीतिकरं भवत्येव। किञ्च यः पठति तस्य महत् कष्टं भवति, अत्यन्तं श्रमसाध्यं बुद्धिसाध्यं। ततश्च वेदपुरुषानुग्रहेण एव सिद्ध्यति। वेदपुरुषानुग्रहमन्तरा कोऽपि घनपारायणे समर्थो न भवति।
बहुजन्मकृत पुण्य प्रभावेण मातापित्रोः गुरूणाम् आशीर्भिः स्वतपसा स्वश्रमेण च यथा वयं वदामः खलु शतेषु जायते शूरः सहस्रेषु च पंडितः वक्ता दशसहस्रेषु दाता भवति वा न वा दशसहस्रेषु वक्ता भवेन्नाम किंच घनपाठी दशलक्षसु अपि एकः न भवति तादृशम् अति कष्टतमम् अति विशिष्टं कार्यं भवति घनपारायणं तस्मादेव घनपाठी इत्युक्तौ सर्वे अत्यन्तम् आदरेण ईश्वर बुद्ध्या तं प्रणमन्ति गौरवं यच्छन्ति किंच एकः घनपाठी कथं सिद्धो भवति इति पश्यामश्चेत् अष्टमे वर्षे उपनीय तदारभ्य गुरुशुश्रूषा पुरस्सरं त्रिकाल स्नान संध्या प्रातः सायं अग्निकार्यं ब्रह्मयज्ञादिकं नित्यं कुर्वन् प्रतिनित्यं 12 घंटा पर्यन्तं यदि कश्चन अध्ययनं करोति परिश्रमं करोति तर्हि 10-12 वर्षानन्तरम् एकः घनपाठी सोऽपि सहस्रेषु सिद्ध्यति अत एव यः मुक्तकण्ठेन अन्यस्य सहायम् अस्वीकृत्य एकाकी सर्वं मनसि निधाय सर्वं कंठस्थं नाम रामायणे यथा वाल्मीकिः शब्दं प्रयुङ्क्ते वाचो विधेयं यथा लवकुशौ रामायणं वाचो विधेयं कृतवन्तौ तद्वत् यस्य सम्पूर्णोऽपि घनपाठः वचसि भवति सः घनपाठी तत्र शास्त्रेषु प्रतिपादितं भवति यत्र अक्षराणां सन्धयः भवन्ति यत्र स्वराणां सन्धयः भवन्ति तत्रैव 33 कोटि देवतानां वासः भवति एतेषां सन्धीनां सम्यक् उच्चारणेन पठनेन स्मरणेन ज्ञानेन च ते सर्वे देवाः प्रीताः भवन्ति तं घनपाठिनम् आश्रित्य सर्वे देवाः वसन्ति सर्वदेवतानां निवासभूतं भवति घनपाठिनः शरीरम् यदि वेदमन्त्राणां पठनेन पाषाणे देवः सुप्रतिष्ठितो भवति तर्हि तान् मन्त्रान् यस्य शरीरे रक्ते हृदये बुद्धौ आजीवनं तिष्ठन्ति तस्य शरीरं देवतामयम् इत्यत्र कः सन्देहः देवतामयः एव भवति वेदपाठी घनपाठी अत एव वेदे प्रशस्तिः दृश्यते यावतीर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यात् अस्तु तर्हि एवं प्रकारेण घनपाठस्य यद् वैशिष्ट्यं तद्विषये किञ्चित् उक्त्वा यः एवं घनपारायणं करोति तस्य विषये पुराणेषु अपि एवं प्रतिपाद्यते घनपारायणं यस्तु सकृत् कुर्यात् द्विजोत्तमः स वै ब्रह्मा स वै विष्णुः स वै रुद्रो न संशयः यः घनं पठति समग्रं घनपारायणं करोति सः एव ब्रह्मा सृष्टिकर्ता चतुर्मुखः सः एव विष्णुः सर्वजगद्रक्षकः पोषकः पालकः सः एव रुद्रः सर्वान् पुनः स्वात्मनि उपसंहर्तुं समर्थः सर्वसमर्थः सर्वज्ञः सर्वशक्तिमान् इति घनपाठी विषये पुराणेषु महती प्रशस्तिः शृणुमः अस्तु इदानीं
मम वचनैः अलम् इदानीं वयम् अत्र यः घनपाठार्थं घनपारायणार्थं प्रवृत्तः अस्ति ब्रह्मश्री अभिनवः घनपाठी युवकः तस्य घनपारायणं किञ्चित् कालं वयं श्रुत्वा अद्यतनसमावेशं समापयामः। सर्वेभ्यः प्रणामाः, धन्यवादाः। घनपारायणश्रवणम् एव अद्यतन अस्माकं सत्रस्य प्रधानम् अंशम् इति सर्वे चिन्तयन्तु। विशिष्य यतो हि वेदसंस्कृतिसमितिः एवं घनपारायणस्य घनपाठस्य घनपाठिनः गौरवं कर्तुम् इच्छति, न केवलम् इच्छति अपि तु कृतवती। तदर्थमेव वेदसंस्कृतिसमितिपक्षतः अस्य घनपारायणस्य सिद्ध्यर्थं दशसहस्ररूप्यात्मकं द्रव्यमपि समित्या प्रदत्तमस्ति। अतः समित्यै पुनः एकवारं तदर्थं कृतज्ञताम् उक्त्वा अहम् इदानीं घनपाठं श्रावयितुं घनपाठिनम् अभिनवम् अनुरुन्धे। भगवन् कृपया वर्गद्वयं घनपाठं श्रावयतु, ततः अद्यतनपारायणस्य समाप्तिः भविष्यति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखं भवेत्। इदानीं वयं घनपाठं शृणुमः। अनन्तरम् अहं सर्वेभ्यः अभिप्रायान् अपि ज्ञातुमिच्छामि। कृपया सावकाशं वदन्तु। ततश्च ये भाग्यनगरे वसन्ति तेभ्यः सर्वेभ्यः मम विनम्रं निवेदनं, सकृद्वा अत्र प्रत्यक्षम् आगच्छन्तु, शृण्वन्तु, पश्यन्तु। अत्र महाप्रसादं भोजनं स्वीकुर्वन्तु। अत्र प्रतिनित्यं वेदार्थचिन्तनमपि जायमानमस्ति, तत्रापि भागं स्वीकुर्वन्तु। ये अन्यत्र वसन्ति ते अपि श्रोतुमर्हन्ति, यतो हि अस्माभिः अत्र यूट्यूब् माध्यमेन सजीवप्रसारणमपि क्रियमाणमस्ति। कृपया तस्यापि लाभं सर्वे स्वीकुर्वन्तु, शृण्वन्तु इति निवेदनम्। इदानीं घनपाठस्य कृते अहं घनपाठिनम् अनुरुन्धे, कृपया आरम्भं करोतु इति। धन्यवादाः। धन्यवादः महोदय। अद्य महद्भाग्यमस्ति घनपाठ यजुर्वेद घनपाठ श्रोतुम् अवकाशं लभ्यते। धन्यवादः। सम्राजं मनीषिणो मनीषिण सम्राजं दर्शनीनां सम्राजं मनीषिणो मनीषिण सम्राजं दर्शनीनां सम्राजं दर्शनीनां सम्राजं दर्शनीनां सम्राजमिति दर्शनीनां देवमर्था स्वदेव देवमर्था सैन्धते स्वदेवमर्था सैन्धते मर्था सैन्धते स्वमर्था सैन्धते समिधते स्वमर्था सैन्धते देशम समिंद्र देशम धरे धरे समिंद्र देशम धरे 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 यज्ञेषु यज्ञेषु यज्ञेषु
जागृत सरिति जागृत से स्वाग्ने ज्ञान स्वाग्ने तत्ते तत्ते ज्ञान स्वाग्ने तत्ते ज्ञान तत्ते तत्ते ज्ञान तत्ते सुवीर्यं सुवीर्यं तत्ते ज्ञान तत्ते सुवीर्यं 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 तत्ते तत्ते सुवीर्यं सत सुवीर्यं तत्ते तत्ते सुवीर्यं सह सुवीर्यं सत सुवीर्यं सुवीर्यं सपुष्यति पुष्यति स सुवीर्यं सुवीर्यं सपुष्यति सुवीर्यमिति सुवीर्यं पुष्यति पुष्यति सत पुष्यति पुष्यतीति पुष्यति सकेतु केतु सकेतरधराणां धराणां केतु सकेतरधराणां केतरधराणां धराणां केतु केतरधराणां भाग्यरकरधराणां केतु केतरधराणां भाग्यः धराणां भाग्यरकरधराणां धराणां भाग्यदेवेतर देवैरकरधराणां धराणां भाग्यदेवैः अग्रदेवेतर देवैरकरदेवेभ्यानां देवेभिरकरदेवेभ्यानां देवेभ्यानां देवेतर देवेभ्यानां भवति ज्ञान सत्सत्तान ज्ञान सत्रोत्रे बिल्वोत्रे विसत्तान ज्ञान सत्रोत्रे भी सत्रोत्रे बिल्वोत्रे भी सत्तहोत्रे हविष्मादे हविष्मादे होत्रे भी सत्तहोत्रे हविष्मादे होत्रे भी हविष्मादे हविष्मादे होत्रे बिल्वोत्रे भी हविष्मादे होत्रे बिल्वोत्रे भी हविष्मादे ति हविष्मादे प्रहोत्रे होत्रे प्रप्रहोत्रे पूर्व पूर्व होत्रे प्रप्रहोत्रे पूर्व होत्रे पूर्व पूर्व होत्रे होत्रे पूर्व मजोज पूर्व होत्रे होत्रे पूर्व मजः पूर्व मजोज पूर्व पूर्व मजोग्न येग्न येव पूर्व पूर्व मजोग्न ये मजोग्न येग्न येव जोग्न ये भरतवर नाग्न येव जोग्न ये भरता नाग्ने भरतवर नाग्न येग्न ये भरता बृहत् बृहत् भारत नाग्न येग्न ये भरता बृहत् भरता बृहत् बृहत् भारत भरता बृहत् बृहति बृहत् विपां ज्योतिं शुभ्योतिं शुभिपां विपां ज्योतिं शुभिभ्राते विभ्राते ज्योतिं शुभिपां विपां ज्योतिं शुभिभ्राते ज्योतिं शुभिभ्राते विभ्राते ज्योतिं शुभिभ्राते न विभ्राते ज्योतिं शुभिभ्राते न विभ्राते न विभ्राते विभ्राते न वेदसे वेदसे न विभ्राते विभ्राते न विदसे न वेदसे वेदसे न वेदसे वेदसैति वेदसे अग्निवर्धन्तु वर्धन्तु अग्निवर्धन्तु नो वर्धन्तु अग्निवर्धन्तु नः वर्धन्तु नो वर्धन्तु नो गिरो गिरो नो वर्धन्तु नो गिराः नो गिरो गिरो नो गिरो यतो गिरो नो गिरो यथाः गिरो यतो गिरो जायाते जायाते यतो गिरो यतो जायाते यतो जायाते जायाते यतो जायाते उत्थाः उत्थो ओ जायाते यतो जायाते उत्थाः जायाते उत्थाः उत्थो ओ जायाते जायाते उत्थाः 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 महेवाजाय वाजाय महेवाजाय द्रवीणाय द्रवीणाय वाजाय महेवाजाय द्रवीणाय वाजाय द्रवीणाय द्रवीणाय वाजाय वाजाय द्रवीणाय दर्शतो दर्शतो द्रवीणाय वाजाय वाजाय द्रवीणाय दर्शतः द्रवीणाय दर्शतो दर्शतो द्रवीणाय द्रवीणाय दर्शतः दर्शतैति दर्शतः अग्नि दृष्टो ये दृष्टो मे दृष्ट्वा धरे धरे दृष्टो मे दृष्ट्वा धरे दृष्ट्वा धरे धरे दृष्ट्वा धरे देवान् देवान् धरे दृष्ट्वा धरे देवान् धरे देवान् देवान् धरे धरे देवान् देवयते देवयते देवान् धरे धरे देवान् देवयते देवान् देवयते याजा होता मंत्रो मंत्रो होता होता मंत्रो भी मंत्रो होता होता मंत्रो भी मंत्रो भी मंत्रो मंत्रो भी मंत्रो मंत्रो भी राजसी राजसी राजस्य तिस्रधाः तनो नस्सनपावक पावक नस्सनपावक पावक पावक नोन पावक दीदी पावक नोन पावक दीदी पावक दीदी पावक पावक दीदी दीदी पावक पावक दीदी द्युमदस्मे अस्मे द्युमदस्मे द्युमदस्मे अस्मे द्युमदस्मे सुवीर्यं सुवीर्यमस्मे द्युमदस्मे सुवीर्यं द्युमदति द्युमदे अस्मे सुवीर्यं सुवीर्यमस्मे अस्मे सुवीर्यं अस्मे इत्यस्मे सुवीर्यमिति सुवीर्यं भगवान् स्तोत्रभ्यो भगवान् स्तोत्रभ्यो अन्तमोन्दाम स्तोत्रभ्यो भगवान् स्तोत्रभ्यो अन्तामः स्तोत्रभ्यो अन्तमोन्दाम स्तोत्रभ्यो अन्ताम स्वस्तये स्वस्तयेन्दाम स्तोत्रभ्यो अन्ताम स्वस्तये स्तोत्रभ्यैति स्तोत्रेभ्यः अन्ताम स्वस्तये स्वस्तये नमोन्दाम स्वस्तये स्वस्तयेति स्वस्तये तद्वा स्वातन्त्रं भाविभ्राविभ्रास् स्वातन्त्रं भाविभ्राविभ्रास् स्वातन्त्रं भाविभ्राः भाविभ्राविभ्रास्वाभिभ्राविभन्यवो विभन्यवो विभ्रास्वात् भाविभ्राविभन्यवाः विभ्राविभन्यवो विभन्यवो विभ्राविभ्राविभन्यवो ज्ञातिवांसो ज्ञातिवांसो विभन्यवो विभ्राविभ्राविभन्यवो ज्ञातिवांसाः विभन्यवो ज्ञातिवांसो ज्ञातिवांसो विभन्यवो विभन्यवो ज्ञातिवांसः संसंज्ञा विवांसो विभन्यवो विभन्यवो ज्ञातिवांसः
Vivan sasam sanjana vivan soja vivan sasaminda tare vivan vivan soja vivan sasaminda de vivan saidi vivan saha saminda de vivan saminda de vivan saidi de vivan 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 sahogatam sahogatam vivan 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 sahogatam vivan di vivan vivan sahogatam sahogatam vivan vivan sahogatam Bhagavati Samagadam Nirvana Nirvana Purohita Purohita Nirvana Purohita Vada Purohita Purohita Vada Vada Purohita Talasya Talasya Purohita Vada Vada Purohita Talasya Purohita Talasya Talasya Purohita Purohita Talasya Vidarshan Vidarshan Talasya Purohita Purohita Talasya Vidarshan Purohita Iti Prahadita Talasya Vidarshan Vidarshan Talasya Talasya Vidarshan Vidarshan Ved Ved Nasta Ved Yajna Yajna Ved Nasta Ved Yajna Ved Yajna Yajna Ved Ved Yajna Shaka Shaka Yajna Ved Ved Yajna Shaka Yajna Shaka Shaka Yajna Yajna Shaka Vijaksha Vijaksha Shaka Yajna Yajna Shaka Vijaksha Shaka Vijaksha Vijaksha Shaka Vijaksha अनुषकित्या अनुषक सह व्यवहार Ved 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 Yajna Yajna Ved Ved Yajna Ved Yajna Yajna Ved Ved Yajna Shaka Shaka Yajna Ved Ved Yajna Shaka Yajna Shaka Shaka Yajna Yajna Shaka Shakitya Shaka Tam Vyavad Tam Vyavad Tam Vyavad Matyo Matyo Vyavad Tam Vyavad Matya Vyavad Matyo Matyo Vyavad Tam Vyavad Matyo मर्त्य उषिक Vyavad Matyo Matyo Vyavad Tam Vyavad Matyo Ushik Ushik Matyo Vyavad Tam Vyavad Matyo Ushik Vyavad Di Vyavad Amartyo Ushik Ushik Matyo Matyo Ushik Duto Duto Ushik Matyo Matyo Ushik Duta Ushik Duto Duto Ushik Ushik Duta Stano Stano Duto Ushik Ushik Duta Stano Duta Stano Stano Duto Duta Stano Stano Jana Agna Dia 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 Samsam Dia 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 Samsam Dia Dia Samsam Trimati Sam Dia Dia Samrimati Samrimati Trimati Samrimati Trimati Trimati Agna Dia Dia Agna Dia Dia Agna Dia Sam Dia Sam Dia Dia Sacheta Sacheta Dia Dia Sacheta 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 Ketu Ketu Sacheta Sacheta Ketu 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 Sacheta Sacheta Ketu Yekesa Yekesa Ketu Sacheta Sacheta Ketu Yekesa Ketu Yekesa Yekesa Ketu Ketu Yekesa Purvya Purvya Yekesa Ketu Ketu Yekesa Purvya Yekesa Purvya Purvya Yekesa Yekesa Purvya Purveti Purvya Kartabhikya Tama Tamtesya Satya Tama Tamtesya Tesya Siriknes Dharani Dharanya Siriknes Dharani Dharani Dharanya Sas Dharani Dharani Di Dharani Vakim Sonam Sonam Vakim Vakim Sonam Sana Shukram Sana Shukram Sonam Vakim Vakim Sonam Sana Shukram Sonam Sana Shukram Sana Shukram Sonam Sonam Sana Shukram Sana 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 Shukram Sonam Sonam Sana Shukram Sana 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 Shukram Sana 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 Shukram Sana Shukram Sana Sana Yatri Yatri Sana Sana Shukram Sana Shukram Sana Sana Yatri Sana Shukram Sana Shukram Sana Sana Yatri Sana Yatri Sana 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 Yatri Yatri Smriti Gandhari Sana Adin Deva Deva Adin Deva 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 महोदय तापरे हाँ महोदय वदन्तु वदन्तु न श्रूयते अस्तु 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 तथैव तथैव समाप्तं कुर्मः न तो हरि ओम् समापयन्तु समापयामः अच्छा कार्यक्रमं समापयामः ये श्रोतुमिच्छन्ति तेषां कृते अहं लिङ्क् प्रेषयामि यूट्यूब् लिङ्क् प्रेषयतु कृपया प्रेषयामि प्रेषयामि अहम् अस्माकं गणे प्रेषयामि प्रेषयतु अवश्यम् अवश्यं धन्यवादः नमो नमः चाट् माध्यमे प्रेषयतु महोदय अवश्यम् अवश्यं प्रेषयामि
Hari Om, members, we could not hear the Rigveda Parayana properly. So I suggest Sarvebhyah YouTube Madhyame Shrunotu iti Abhyarthana Karomi. YouTube link प्रेषयामः. इदानीं chat माध्यमे प्रेषयामः. Guruji प्रेषयति. So link द्वारा YouTube link द्वारा शृणोतु इति अभ्यर्थना. इदानीम् अस्माकं कार्यक्रमं समाप्तं कुर्मः. लिंक प्रेषणानन्तरं. प्रयत्नं करोमि. काप्रे महोदय. लिंक प्रेषयतु महोदय. चाट् माध्यमे प्रेषयतु. अस्माकं चाट् माध्यमे प्रेषय. प्रेषित महोदय लिंक कृपया पश्यतु. धन्यवादः. धन्यवादः महोदय. सर्वेभ्यः लिंक पश्यन्तु. लिंक चोदनं कृत्वा यूट्यूब माध्यमे पश्यन्तु इति अभ्यर्थना. इदानीम् अस्माकं कार्यक्रमं समापनं कुर्मः. प्रार्थना गायामि. ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. सत्यं वद, धर्मं चर, सर्वे जनाः सुखिनो भवन्तु. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म, तस्मै श्रीगुरवे नमः. हरिः ओम्. इदानीं जनगणमन गायामः. सर्वेभ्यः उत्तिष्ठन्तु. अस्तु. अहं गायामि महोदय. सौगन्धि. गायतु.
ಧನ್ಯವಾದ. जनगण मन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड उत्कल वंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष माहे गाहे तव जय गाता जनगण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे जय हरि जय हिंद, जय हिंद, जय जय श्री श्री राम, राम जय श्री राम. धन्यवाद.